ॐ पुण्यश्लोको नलो राजा पुण्यश्लोको जनार्दनः पुण्यश्लोका च वेदेहि पुण्यश्लोको युधिष्ठिरः अश्वत्थामा बले व्यासो हनुमान् विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः सप्तैतानि स्मरे नित्यं मार्कण्डेय यथाष्टमां जीवेद्वर्षशतं सङ्ग्राम् अपमृत्युविवर्जितः करकोटकस्य नागस्य दमयन्त्या नलस्य च ऋतुपर्णस्य राजर्षे कीर्तनं कलिनाशनां वारांस्यां भैरवो देवः संसारभयनाशनः अनेकजन्मगतं पापं स्मरणेन विनश्यति। वाराणस्यां पूर्वभागे व्यासो नारायणः स्वयं तस्य स्मरणमात्रेण अज्ञानी ज्ञानवान् भवेत्। वाराणस्यां पश्चिमे भागे भीमचण्डी महासती तस्याः स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यामुत्तरभागे सुमन्तुर्नाम वैदिजः तस्य स्मरणमात्रेण निवेदनो धनवान् भवेत्। वाराणस्यां दक्षिणे भागे कुक्कुटो नाम ब्राह्मणः तस्य स्मरणमात्रेण दुःस्वप्नः सुस्वप्नो भवेत्। उमा उषा च भेदेहि रमा गङ्गेति पञ्चकां प्रातरेव पठे नित्यं सौभाग्यं वर्धते सदा। सोमनाथो वैद्यनाथो धन्वन्तरिरथाश्विनौ पञ्चैतानि यः स्मरे नित्यं व्याधिस्तस्य न जायते। कपिला कलियो अनन्तो वासुकिस्तक्षकस्तथा पञ्चैतानि स्मरो नित्यं विषबाधा न जायते। हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधां पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनाम् आदित्यस्योपेन्द्रस्य चक्रपाणिर्महेश्वरः दण्डपाणि प्रतापीशात् श्रुतं बाधा न बाधते। वसुर्वरुण सोमौ च सरस्वती च सागरः पञ्चैतानि स्मरेद्यस्तु तस्मात्स्यं न बाधते। सनत्कुमारदेवर्षिर्सुखभीष्वपल्मवङ्गमाः पञ्चैतानि स्मरो नित्यं कामस्तस्य न बाधते। रामलक्ष्मणौ सीता च सुग्रीवौ हनुमान् कपिः पञ्चैतानि स्मरो नित्यं महाबाधा प्रमुच्यते। विश्वेशं माधवं दुण्डीं दण्डपाणिं च भैरवां वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकां। महर्षि भगवान् व्यासः कत्वे मां संहितां पुरा श्लोके चतुर्भिर्धर्मात्मा पुत्रमध्यापयच्छुकां माता पितृसहस्राणि पुत्रदाराशतानि च संसारेष्वनुभूतानि यान्ति यास्यन्ति चापरे। हर्षस्थानसहस्राणि भयस्थानि शतानि च दिवसे दिवसे मूढमाविशन्ति न पण्डिताम्। ऊर्ध्वबाहुर्वैरम्येष न कश्चिच्छरोति मे। धर्मार्थस्य कामस्य किमर्थं न सेव्यते। न जातु कामान् भयान् लोभात् धर्मं त्यजेज्जीवतस्यपि हेतोः। धर्मो नित्यसुखं दुःखे त्वनित्ये जीवो नित्यो हेतुरस्य त्वनित्यः। इमां भारतसावित्रीं प्रातरुत्थाय यः पठेत् स भारतफलं प्राप्य परं ब्रह्माधिगच्छति। ॐ पुण्यश्लोको नलो राजा पुण्यश्लोको जनार्दनः पुण्यश्लोका च वेदेहि पुण्यश्लोको युधिष्ठिरः। अश्वत्थामा बलव्यासो हनुमाश विभीषणः कृपः परशुरामश्च सपते ते चिरजीविनः। सप्तेतानि स्मरे नित्यं मार्कण्डे यथाष्टमां जीवेद्वर्षशतं सङ्ग्राम् अपमृत्युविवर्जितः। करकोटकस्य नागस्य दमयन्त्या नलस्य च ऋतुपर्णस्य राजर्षे कीर्तनं कलिनाशनां। वारांस्यां भैरवो देवः संसारभयनाशनः। अनेकजन्मगतं पापं स्मरणेन विनश्यति। वाराणस्यां पूर्वभागे व्यासो नारायणः स्वयं तस्य स्मरणमात्रेण अज्ञानी ज्ञानवान् भवेत्। वाराणस्यां पश्चिमे भागे भीमचण्डी महासती तस्याः स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यामुत्तरभागे सुमन्तुर्नाम वैद्यः तस्य स्मरणमात्रेण निवेदनो धनवान् भवेत्। वाराणस्यां दक्षिणे भागे कुक्कुटो नाम ब्राह्मणः तस्य स्मरणमात्रेण दुःस्वप्नः सुस्वप्नो भवेत्। उमा उषा च भेदेहि रमा गङ्गेति पञ्चकां प्रातरेव पठे नित्यं सौभाग्यं वर्धते सदा। सोमनाथो वैद्यनाथो धन्वन्तरिरथाश्विनौ पञ्चेतानि यः स्मरे नित्यं व्याधिस्तस्य न जायते। कपिला कलियो अनन्तो वासुकिस्तक्षकस्तथा पञ्चेतानि स्मरो नित्यं विषबाधा न जायते। हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम्। आदित्यस्योपेन्द्रस्य चक्रपाणिर्महेश्वरः दण्डपाणि प्रतापीशात् श्रुतं बाधा न बाधते। वसुर्वरुण सोमौ च सरस्वती च सागरः पञ्चेतानि स्मरेद्यस्तु तस्मात्स्यं न बाधते। सनत्कुमारदेवर्षिर्सुखभीष्वपल्मवङ्गमाः पञ्चेतानि स्मरो नित्यं कामस्तस्य न बाधते। रामलक्ष्मणौ सीता च सुग्रीवौ हनुमान् कपिः पञ्चेतानि स्मरो नित्यं महाबाधा प्रमुच्यते। विश्वेशं माधवं दुण्डीं दण्डपाणिं च भैरवां वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकाम्। महर्षि भगवान् व्यासः कत्वेमां संहितां पुरा। श्लोके चतुर्भिर्धर्मात्मा पुत्वमध्यापयच्छुकां। माता पितृसहस्वामी पुत्रदारासतानि च। संसारेष्वनुभूतानि यान्ति यास्यन्ति चापरे। हर्षस्थानसहस्वामी भयस्थानि शतानि च। दिवसे दिवसे मूढमाविशन्ति न पण्डिताम्। ऊर्ध्वबाहुर्वैरोम्येष न कश्चिच्छरोति मे। धर्मार्थस्य कामस्य किमर्थं न सेव्यते। न जातु कामान् भयान् लोभात् धर्मं त्यजेज्जीवतस्यपि हेतोः। धर्मो नित्यसुखं दुःखे त्वनित्ये जीवो नित्यो हेतुरस्य त्वनित्यः। इमां भारतसावित्रीं प्रातरुत्थाय यः पठेत् स भारतफलं प्राप्य परं ब्रह्माधिगच्छति। ॐ पुण्यश्लोको नलो राजा पुण्यश्लोको जनार्दनः। पुण्यश्लोका च वेदेहि पुण्यश्लोको युधिष्ठिरः। अश्वत्थामा बले व्यासो हनुमाश विभीषणः। कृपः परशुरामश्च शपते ते चिरजीविनः। सप्तैतानि स्मरे नित्यं मार्कण्डेयथाष्टमां। जीवेद्वर्षशतं सङ्ग्राम् अपमृत्युविवर्जितः। करकोटकस्य नागस्य दमयन्त्या नलस्य च। ऋतुपर्णस्य राजर्षे कीर्तनं कलिनाशनां। वारांस्यां भैरवो देवः संसारभयनाशनः। अनेकजन्मगतं पापं स्मरणेन विनश्यति। वाराणस्यां पूर्वभागे व्यासो नारायणः स्वयं। तस्य स्मरणमात्रेण अज्ञानी ज्ञानवान् भवेत्। वाराणस्यां पश्चिमे भागे भीमचण्डी महासती। तस्याः स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यामुत्तरभागे सुमन्तुर्नाम वैद्यः। तस्य स्मरणमात्रेण निवेदनो धनवान् भवेत्। वाराणस्यां दक्षिणे भागे कुक्कुटो नाम ब्राह्मणः। तस्य स्मरणमात्रेण दुःस्वप्नः सुस्वप्नो भवेत्। उमा उषा च भेदेहि रमा गङ्गेति पञ्चकां। प्रातरेव पठे नित्यं सौभाग्यं वर्धते सदा। सोमनाथो वैद्यनाथो धन्वन्तविरथाश्विनौ। पञ्चेतानि यः स्मरे नित्यं व्याधिस्तस्य न जायते। कपिला कलियो अनन्तो वासुकिस्तक्षकस्तथा। पञ्चेतानि स्मरो नित्यं विषबाधा न जायते। हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधां। पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनाम्। आदित्यस्योपेन्द्रस्य चक्रपाणिर्महेश्वरः। दण्डपाणि प्रतापीशात् श्रुतं बाधा न बाधते। वसुर्वरुण सोमौ च सरस्वती च सागरः। पञ्चैतानि स्मरेद्यस्तु तस्मात्स्यं न बाधते। सनत्कुमारदेवर्षिर् सुखभीष्वपल्मवङ्गमाः। पञ्चैतानि स्मभो नित्यं कामस्तस्य न बाधते। रामलक्ष्मणौ सीता च सुग्रीवौ हनुमान् कपिः। पञ्चैतानि स्मभो नित्यं महाबाधा प्रमुच्यते। विश्वेशं माधवं दुण्डीं दण्डपाणिं च भैरवां वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकां। महर्षि भगवान् व्यासः कत्वे मां संहितां पुरा। श्लोके चतुर्भिर्धर्मात्मा पुत्रमध्यापयच्छुकां। माता पितृसहस्राणि पुत्रदाराशतानि च संसारेष्वनुभूतानि यान्ति यास्यन्ति चापरे। हर्षस्थानसहस्राणि भयस्थानि शतानि च दिवसे दिवसे मूढमाविशन्ति न पण्डिताम्। ऊर्ध्वबाहुर्वैरोम्येष न कश्चिच्छरोति मे। धर्मार्थस्य कामस्य किमर्थं न सेव्यते। न जातु कामान् भयान् लोभात् धर्मं त्यजेज्जीवतस्यपि हेतोः। धर्मो नित्यसुखं दुःखे त्वनित्ये जीवो नित्यो हेतुरस्य त्वनित्यः। इमां भारतसावित्रीं प्रातरुत्थाय यः पठेत् स भारतफलं प्राप्य परं ब्रह्माधिगच्छति। ॐ पुण्यश्लोको नलो राजा पुण्यश्लोको जनार्दनः पुण्यश्लोका च वेदेहि पुण्यश्लोको युधिष्ठिरः। अश्वत्थामा बले व्यासो हनुमाश विभीषणः कृपः परशुरामश्च सपते ते चिरजीविनः। सप्तैतानि स्मरे नित्यं मारकण्डे यथाष्टमां। जीवेद्वर्षशतं सङ्ग्राम् अपमृत्युविवर्जितः। करकोटकस्य नागस्य दमयन्त्या नलस्य च ऋतुपर्णस्य राजर्षे कीर्तनं कलिनाशनां। वारांस्यां भैरवो देवः संसारभयनाशनः। अनेकजन्मगतं पापं स्मरणेन विनश्यति। वाराणस्यां पूर्वभागे व्यासो नारायणः स्वयं। तस्य स्मरणमात्रेण अज्ञानी ज्ञानवान् भवेत्। वाराणस्यां पश्चिमे भागे भीमचण्डी महासती। तस्याः स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यामुत्तरभागे सुमन्तुर्नाम वैदिजः। तस्य स्मरणमात्रेण निवेदनो धनवान् भवेत्। वाराणस्यां दक्षिणे भागे कुक्कुटो नाम ब्राह्मणः। तस्य स्मरणमात्रेण दुःस्वप्नः सुस्वप्नो भवेत्। उमा उषा च देहि रमा गङ्गेति पञ्चकां। प्रातरेव पठे नित्यं सौभाग्यं वर्धते सदा। सोमनाथो वैद्यनाथो धन्वन्तविरथाश्विनौ। पञ्चैतानि यः स्मरे नित्यं व्याधिस्तस्य न जायते। कपिला कलियो अनन्तो वासुकिस्तक्षकस्तथा। पञ्चैतानि स्मरो नित्यं विषबाधा न जायते। हरं हरिं हरिश्चन्द्रम् हनुमन्तं हलायुधं पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनम् आदित्यस्योपेन्द्रस्य चक्रपाणिर्महेश्वरः दण्डपाणि प्रतापीशात् श्रुतं बाधा न बाधते। वसुर्वरुण सोमौ च सरस्वती च सागरः पञ्चैतानि स्मरेद्यस्तु तस्मात्स्यं न बाधते। सनत्कुमारदेवर्षिर्सुखभीष्वपल्मवङ्गमाः पञ्चैतानि स्मरो नित्यं कामस्तस्य न बाधते। रामलक्ष्मणौ सीता च सुग्रीवौ हनुमान् कपिः पञ्चैतानि स्मरो नित्यं महाबाधा प्रमुच्यते। विश्वेशं माधवं दुण्डीं दण्डपाणिं च भैरवां वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकां। महर्षि भगवान् व्यासः कत्वे मां संहितां पुरा श्लोके चतुर्भिर्धर्मात्मा पुत्रमध्यापयच्छुकां। माता पितृसहस्राणि पुत्रदाराशतानि च संसारे स्वनुभूतानि यान्ति यास्यन्ति चापरे। हर्षस्थानसहस्राणि भयस्थानि शतानि च दिवसे दिवसे मूढमाविशन्ति न पण्डिताम्। ऊर्ध्वबाहुर्वैरोम्येष न कश्चिच्छरोति मे। धर्मार्थस्य कामस्य किमर्थं न सेव्यते। न जातु कामान् भयान् लोभात् धर्मं त्यजेज्जीवतस्यपि हेतोः। धर्मो नित्यसुखं दुःखे त्वनित्ये जीवो नित्यो हेतुरस्य त्वनित्यः। इमां भारतसावित्रीं प्रातरुत्थाय यः पठेत् स भारतफलं प्राप्य परं ब्रह्माधिगच्छति। ॐ पुण्यश्लोको नलो राजा पुण्यश्लोको जनार्दनः पुण्यश्लोका च वेदेहि पुण्यश्लोको युधिष्ठिरः। अश्वत्थामा बले व्यासो हनुमाश विभीषणः कृपः परशुरामश्च शपते ते चिरजीविनः। सप्तैतानि स्मरे नित्यं मार्कण्डे यथाष्टमां जीवेद्वर्षशतं सङ्ग्राम् अपमृत्युविवर्जितः। करकोटकस्य नागस्य दमयन्त्या नलस्य च ऋतुपर्णस्य राजर्षे कीर्तनं कलिनाशनां। वारांस्यां भैरवो देवः संसारभयनाशनः। अनेकजन्मगतं पापं स्मरणेन विनश्यति। वाराणस्यां पूर्वभागे व्यासो नारायणः स्वयं तस्य स्मरणमात्रेण अज्ञानी ज्ञानवान् भवेत्। वाराणस्यां पश्चिमे भागे भीमचण्डी महासती तस्याः स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यामुत्तरभागे सुमन्तुर्नाम वैदिजः तस्य स्मरणमात्रेण निवेदनो धनवान् भवेत्। वाराणस्यां दक्षिणे भागे कुक्कुटो नाम ब्राह्मणः तस्य स्मरणमात्रेण दुःस्वप्नः सुस्वप्नो भवेत्। उमा उषा च भेदेहि। रमा गङ्गेति पञ्चकां प्रातरेव पठे नित्यं सौभाग्यं वर्धते सदा। सोमनाथो वैद्यनाथो धन्वन्तरिरथाश्विनौ पञ्चेतानि यः स्मरे नित्यं व्याधिस्तस्य न जायते। कपिला कलियो अनन्तो वासुकिस्तक्षकस्तथा पञ्चेतानि स्मरो नित्यं विषबाधा न जायते। हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधां पञ्चकं वै स्मरे नित्यं घोरसङ्कटनाशनाम्। आदित्यस्योपेन्द्रस्य चक्रपाणिर्महेश्वरः दण्डपाणि प्रतापीशात् श्रुतं बाधा न बाधते। वसुर्वरुणसोमौ च सरस्वती च सागरः पञ्चेतानि स्मरेद्यस्तु तस्मात्तस्यं न बाधते। सनत्कुमारदेवर्षिर्सुखभीष्वपल्मवङ्गमाः पञ्चेतानि स्मरो नित्यं कामस्तस्य न बाधते। रामलक्ष्मणौ सीता च सुग्रीवौ हनुमान् कपिः पञ्चेतानि स्मरो नित्यं महाबाधा प्रमुच्यते। विश्वेशं माधवं दुण्डीं दण्डपाणिं च भैरवां वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकां। महर्षि भगवान् व्यासः कत्वे मां संहितां पुरा श्लोके चतुर्भिर्धर्मात्मा पुत्रमध्यापयच्छुकां। माता पितृसहस्राणि पुत्रदाराशतानि च संसारेष्वनुभूतानि यान्ति यास्यन्ति चापरे। हर्षस्थानसहस्राणि भयस्थानि शतानि च दिवसे दिवसे मूढमाविशन्ति न पण्डिताम्। ऊर्ध्वबाहुर्वैरोम्येष न कश्चिच्छरोति मे। धर्मार्थस्य कामस्य किमर्थं न सेव्यते। न जातु कामान् भयान् लोभात् धर्मं त्यजेज्जीवतस्यपि हेतोः। धर्मो नित्यसुखं दुःखे त्वनित्ये जीवो नित्यो हेतुरस्य त्वनित्यः। इमां भारतसावित्रीं प्रातरुत्थाय यः पठेत् स भारतफलं प्राप्य परं ब्रह्माधिगच्छति।